स्वागतम अतिथि जनानाम मंगलम स्वागतम। अहम स्वराली जोशी बीए तृतीय वर्षा छात्रा अतिथि प्राध्यापिकानाम छात्रानाम च स्वागतम करोमि। सुमुख्या मधुरा दिव्या गीर्वाण प्रति तस्या हि काव्यम मधुरम तस्माद् अपि सुभाषितम्। नूनम संस्कृत भाषायाः प्रभावः जनश्नु अस्ति। कतिपयाः छात्राः संस्कृत अध्ययनार्थम् उत्सुकाः सन्ति। संस्कृत भाषायाः जाज्वल्यः इतिहासः तस्याः संस्कृत धारणशीलता अपि वयं दृष्टव्या। संस्कृत कदाचित् भारतस्य लोकभाषा राज्यभाषा च आसीत् इति इतिहासविदां सम्मतम् इति। साहित्ये दर्शने गणिते ज्ञाने विज्ञाने शिल्पे कलासु किं बहुना नाभूत् कथमपि क्षेत्रं यत्र संस्कृतस्य उत्कर्षः तथा च सहभागः न दृश्यते। भारतीय संस्कृते यथार्थ संस्कृतभाषायाः अध्ययनम् आवश्यकम् एव। संस्कृतभाषा सङ्गणकं कृते सर्वोत्तमा इति विदविद अपि निर्णीतम् अस्ति। संस्कृतभाषायाः इदं महत्त्वं ज्ञात्वा प्रतिवर्षे महाविद्यालयस्य संस्कृत नैकानाम् उपक्रमाणाम् आयोजनं करोति। इमे उपक्रमाः छात्राणां कृते उत्साहवर्धकाः आनन्ददायकाः च सन्ति। यथा प्रतिविभाग सम्भाषणशिबिरस्य आयोजनं करोति तद्वत् अस्मिन् वर्षे अपि किन्तु करोना संक्रमणेन तत् आयोजनम् ऑनलाइन अस्ति। सरस्वती विद्यायाः देवताः वयस्य उपासकाः अतः कार्यक्रमस्य प्रारम्भे अहं सरस्वत्याः स्तवनं करोमि। या कुन्देन्दु तुषारहार धवला या शुभ्रवस्त्रामृता या वीणा वरदण्ड मण्डितकरा या श्वेत पद्मासना या ब्रह्मा शंकर प्रभुतिभिर् देवै सदा वन्दिता पद्मासंस्थिता वन्दे तां परमेश्वरी भगवती बुद्धिप्रदां शारदां। अहम् शब्दसुमनेन संभाषणशिबिरस्य प्रमुख अतिथि डॉक्टर पराग जोशी महोदयस्य तथा अस्माकं प्राचार्या डॉक्टर वसुधा पुरोहित महोदयायाः विभाग प्रमुखा डॉक्टर मीनल श्रीगिरिवार महोदया संस्कृत शिक्षिका माधुरी भावसार महोदया प्रतिभा धोंडकर महोदया खाड़े महोदयस्य स्वागतं करोमि। इदानीं संस्कृत संभाषण शिबिरस्य भूमिका स्थापयितुं विभाग प्रमुखा डॉक्टर मीनल श्रीगिरिवार महोदयां विनंतिं करोमि। नमो नमः। अहम् अधिकं न वदामि। यद्वयं सर्वे जनाः डॉक्टर पराग महोदयं श्रोतुम् इच्छामः अतः किञ्चिदेव संस्कृत संभाषणस्य का भूमिका अस्ति, किमर्थं वयम् एतत् संस्कृत संभाषणस्य आयोजनं कुर्मः, तत् केवलं महोदयः जानाति इति, सः जानाति, तथापि एतत् अस्माकं परम्परा अस्ति, अतः अहं किञ्चिदेव वदामि। संस्कृतभाषायाः अन्यत् नाम सुसरस्वती इति वयं जानीमः। सरस्वत्याः अपरं नाम वाग्देवी इति। वाग्देव्याः पूजा कथं करणीया? पुष्पैः, अर्चनां कृत्वा वा नीराजनं कृत्वा? नैव। वाग्देव्याः यदि पूजनं तत्तु वचसा एव केवलम्। अतः संस्कृतेन सम्भाषणम् इत्येव वाग्भासः नास्ति। श्रवणं, भाषणं, पठनं, लेखनं, भाषायाः चतुर्णामपि शिक्षणम् आवश्यकम्। तेषु भाषणम्
अत्यन्तं प्रधानम् यतः भाषति इति भाषा भाष्यमानत्वं विना संस्कृतस्य भाषत्वेन न सिद्ध्यति संस्कृत संभाषणेन संवादेन व्यवहारेण च भाषाभ्यासः अत्यन्तं सरलतया भवति वयं पश्यामः यत् बहुकालं यावत् संस्कृतं पठित्वापि अनया भाषया भाषाविष्कार भाव आविष्कारान् कर्तुं न शक्नुमः तेन किं भोः तेन पठनेन कोऽपि लाभः न तस्य प्रयोजनमेव न यदि भाषणं कर्तुं तथापि केवलं भाषान्तरं जनाः एवं वदन्ति भाषान्तरम् उपलब्धम् अस्ति तर्हि तत् पठित्वा एवं वयं संस्कृतं पठामः किन्तु केवलं भाषान्तरं पठित्वा संस्कृतभाषायाः तत्त्वज्ञानं साहित्यस्य अमृतरसापानं कथं कर्तुं शक्नुमः वयम् अतः संस्कृतसम्भाषणमेव आवश्यकम् इति ज्ञात्वा अस्मिन् संस्कृतसम्भाषणवर्गस्य आयोजनं प्रतिवर्षं वयं कुर्मः एतावदेव भूमिका अस्ति तर्हि महोदय अपि तत् जानातु इति एव अस्माकम् इच्छा आसीत् छात्राः बहुवारम् एवं वदन्ति यत् महोदय भाषान्तरं तु अस्ति एव महाराष्ट्रमध्ये तु भाषान्तरपद्धत्या एव सर्वत्र परीक्षाः चलति तर्हि सम्भाषणस्य का आवश्यकता तर्हि कृपया भवान् तत् एकवारं पुनः तत् छात्रान् भवतः विभिन्नशैल्या वदतु इति मम प्रार्थना अस्ति धन्यवाद महोदय अस्मिन् कार्यक्रमस्य प्रमुख अतिथि डॉक्टर पराग जोशी महोदयस्य परिचयं करोति मम सखी मानसी मुळे तयारी करता करता ऐकते कर्नाटकस्य कविकुलदास विश्वविद्यालयस्य सहायक प्राध्यापक पदेन सममेव अनेक भाषा विभागस्य अध्यक्षपदमपि अलङ्कुरुते अद्य अनेकविध प्राप्त विद्युत डॉक्टर हृदयेन दर्शन लब्धम् अस्माकं भाग्यम् धन्यवादः धन्यवाद मानसी अधुना अहम् डॉक्टर पराग जोशी महोदयं प्रार्थये यत् अस्मान् मार्गदर्शनं करोतु इति ये तो है आवाज माझा हो सर नमस्ते सर्वेभ्यः उद्घाट्य योग कलया हृदयाब्जकोशं धन्येश रुचिगृह्यमाणः यः प्रस्फुरत्यविरतं परिपूर्णरूपः श्रेयस्समे दिशतु शाश्वतिकं मुकुन्दः नमः सभायै साध्यक्षायै डॉक्टर सौ इंदिराबाई भास्करराव पाठक महिला महाविद्यालयः औरंगाबाद नगरम् एतेन महाविद्यालयेन संस्कृत संभाषण शिबिरं विशेषतया छात्राणां कृते आयोजितम् अस्ति अस्य शिबिरस्य उद्घाटन कार्यक्रमे उपस्थिता महाविद्यालयस्य अस्य प्राचार्य डॉक्टर वसुधा पुरोहित महोदया तथा संस्कृत विभाग प्रमुख डॉक्टर मीनल श्रीगिरिवार महोदया एवञ्च अन्ये संस्कृतानुरागिनः सर्वेपि अध्यापकाः छात्राः सर्वान् प्रति नमस्कारः वस्तुतः बहु सरलतया लघु लघु वाक्यैः संस्कृत संभाषणस्य महत्त्वं संस्कृत भाषायाः महत्त्वं किम् अस्ति अत्र उपस्थापयामि मध्ये कदाचित् मराठीभाषायां वदामि यदि अपेक्षते चेत् ऐ छात्राः भाषायाः अध्ययनस्य कश्चन क्रमः भवति
क्रमः इत्युक्ते एकैकशः भाषा अवगम्यते कथं वयम् अस्माकं गृहे पश्यामः अस्माकं कुटुम्बे लघु बालकस्य यदा जन्म जायते तदा आरम्भे सः वक्तुं शक्नोति वा सः सम्भाषणं कर्तुं समर्थः भवति वा स तु केवलं रोदनं करोति तावदेव जानाति केवलं रोदनं करोति तथापि माता किं करोति तस्य पुरतः किमपि किमपि वदन्ति भवति एवं नास्ति तथा नास्ति किमपि शिशुगीतं गायति कदाचित् किमपि लोरी गीतं गायति किमपि भजनं गायति कीर्तनं गायति लघु लघु आख्याति नमस्कारं करोतु विठ्ठल विठ्ठल इति वदतु सः लघु बालकः किमपि नावगच्छति किमपि न ज्ञायते किन्तु श्रवणं करोति सः श्रुत्वा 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 तस्य परिचयः भवति क्रमेण सः किञ्चित् वक्तुम् आरभते वक्तुं प्रयासं करोति आरम्भे लघु लघु शब्दद्वयं मामा बाबा यत् सरलमस्ति तदादौ वदति सः किन्तु कथं वदति यतोहि पूर्वं तस्य पुरतः तस्य माता बालकस्य माता बहुवारं वदन्ती भवति मामा मामा काका काका तर्हि एतत् श्रुत्वा सः अपि तत् पुनरुच्चारयति उच्चारणं करोति किञ्चित् इतोपि एकवर्षानन्तरं वर्षद्वयस्य यदा सः बालकः जायते तदा सः लघु लघु पदानि वक्तुं पारयति तर्हि यथा अस्माकं कुटुम्बे अस्माकं गृहे कश्चन शिशुः शिशुः नाम बालकः लघु बालकः सः श्रुतश्रवणसंस्कारेण भाषणं कर्तुं प्रारम्भं करोति पुनः यदा शालायां गच्छति तदा पठनं कर्तुं पारयति तदनन्तरं च गत्वा लिखितुं प्रभवति इति अयं क्रमः अस्ति भाषायाः अध्ययनस्य श्रवणं चरणं पठनम् अथवा वाचनं तदनन्तरम् अस्ति अन्तिमं लेखनम् LSR इति उच्यते तर्हि एतद् किम् अस्ति भाषायाः अध्ययनस्य एकं मध्यते श्रवणं यावद् अधिकं जायते तावद् भाषणं कर्तुं सरलं भवति इदानीं दशदिनात्मकसंस्कृतसम्भाषणशिबिरमस्ति प्रतिदिनं घण्टा एकघण्टा घण्टाद्वयं यावद् भवन्तः शृण्वन्ति श्रुत्वा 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 मम नाम पर्वतः नाम किम् इति श्रुत्वा अभ्यासः जायते तदनन्तरं वाक्यानि वक्तुमपि पारयन्ति किन्तु अनन्तरं किम् दशदिनानन्तरं पुनः सर्वं विस्मरणं भवति अतः सर्वदा श्रवणं यथा भवेत् तथा संस्कृतगीतानि श्रोतव्यानि संस्कृतकथाः श्रोतव्याः इदानीम् आधुनिककाले इण्टर्नेट् मध्ये संस्कृतकथाः बहुधा उपलभ्यन्ते स्टोरीटेल् आप् इति एतावद् यथा अस्ति खलु तथा संस्कृतकथानामपि संस्कृतगीतानामपि एप्स् सन्ति तर्हि तदुपयुज्य शृण्वन्तु सम्प्रति वार्ताः श्रूयन्तां प्रतिदिनं वार्ताः आगच्छन्ति संस्कृतेन तर्हि प्रातः सायङ्काले DD न्यूस् मध्ये वार्तां शृण्वन्तु यावद् अधिकतया संस्कृतस्य श्रवणसंस्कारः जायते श्रवणं जायते श्रुत्वा श्रुत्वा एव भाषणं कर्तुं वयं शक्नुमः इदानीं सम्भाषणं इति किञ्चित् कौशलमपि अस्ति इट् इस् अन् स्किल् किञ्चित् कौशल्यमपि अस्ति तत्र किन्तु अहं किं वदामि बहु सुललितम् अनर्गलम् अस्खलितं संस्कृतसम्भाषणं कर्तुं शक्यते खलु एकं वदन्तु वयं प्रथमकक्षातः आरभ्य द्वादशीकक्षापर्यन्तम् अनिवार्यरूपेण कम्पल्सरी रूपेण आङ्ग्लं पठामः इङ्ग्रजी भाषां पठामः किं वयं बहु सम्यक्तया वक्तुं शक्नुमः वा आङ्ग्लभाषया सर्वेपि न शक्नुवन्ति
केवलं व्यावहारिक आङ्ग्लभाषां वयं जानीमः वाट् इस् युवर् नेम् वाट् आर् यू डूयिङ्ग् हौ आर् यू तर्हि एतत् किमपि संस्कृत इङ्ग्लिश् कम्युनिकेशन् स्किल् नास्ति एतत् केवलं व्यावहारिकसम्भाषणं तर्हि संस्कृतेन अपि व्यावहारिकसम्भाषणं भवन्तः अधिगच्छन्तु सम्भाषणकौशल्यं मास्तु श्लोकानाम् उद्धरणं मास्तु किन्तु सामान्यवाक्यानि लघु लघु वाक्यानि तु अवश्यं कर्तुं शक्यन्ते खलु सम्भाषणस्य महत्त्वं किम् इत्युक्ते वदामि एकं सुभाषितं भवद्भिः श्रुतं स्यात् कदाचित् नीतिशतकस्य सुभाषितमिदं वर्तते एकः श्लोकः कदाचित् पूर्वं पठितः अपि स्यात् केयूराः न विभूषयन्ति पुरुषं धारा न चन्द्रोज्ज्वलाः न स्नानं न विलेपनं न कुसुमं नालङ्कृताः मूर्धजाः वाण्येका समलङ्करोति पुरुषं या संस्कृता धार्यते क्षीयन्ते खलु भूषणानि सततं वाग्भूषणं भूषणम् बहु सुन्दरतया गातुमपि शक्यते अयं श्लोकः संस्कृतस्य एतदेव वैशिष्ट्यं खलु गेयता अपि अस्ति पद्यरचना अपि वर्तते उपस्थापयितुमपि शक्यते बहवः कदाचित् श्रुतवन्तः स्युः एतत् श्लोकं केयूरा न विभूषयन्ति पुरुषं हारा न चन्द्रोज्ज्वलाः न स्नानं न विलेपनं न कुसुमं नालङ्कृता मूर्धजाः वाण्येका समलङ्करोति पुरुषं या संस्कृता धार्यते क्षीयन्ते खलु भूषणानि सततं वाग्भूषणं भूषणम् एतस्य सरलम् अर्थं वदामि मनुष्यः स्वजीवने बहुविध अलङ्काराणाम् उपयोगं करोति केयूराः इत्युक्ते अलङ्काराः ओर्नमेण्ट्स् इति अर्थः न विभूषयन्ति पुरुषम् अर्थात् अलङ्काराणां माध्यमेन सौन्दर्यं न प्राप्यते न हाराः न चन्द्रोज्ज्वलाः मौक्तिकहारः वा कङ्कणं वा केयूराः वा एतत् सर्वमपि सौन्दर्यं न प्रददाति न स्नानं न विलेपनं चन्दनादिविलेपनं सुगन्धादिविलेपनं स्नानादिकम् अभ्यङ्गं स्नानं तत्सर्वमपि सौन्दर्यं न प्रददाति मूर्धजाः केशाः सुन्दरकेशरचना अपि सौन्दर्यं न प्रददाति तर्हि केन सौन्दर्यं प्राप्यते विभूषणं किमस्ति तादृशं विभूषणं किमस्ति अलङ्कारः सः कः अस्ति येन मनुष्यः सुन्दरः भवति इति चेत् वाणी एका वाणी एका एका वाणी एव अर्थात् वाक् वाग्मिता एव समलङ्करोति पुरुषं तत्रापि पुनः उक्तमस्ति किं या संस्कृता अर्थात् या वाणी या भाषा सुसंस्कृता अस्ति संस्कारिता वर्तते शुद्धा वर्तते पवित्रा वर्तते सा संस्कृता वाणी पुरुषं समलङ्करोति यतोहि स्नानं केयूराः मौक्तिकहारः चन्दनलेपनादिकं सर्वमपि क्षीयते नष्टं भवति अद्य अहं चन्दनलेपनं करोमि चेत् श्वः करणीयं वा अवश्यं करणीयं यतोहि सायङ्कालपर्यन्तं तस्य चन्दनस्य सुगन्धः नश्यति मौक्तिकहारः मया धृतः सः मौक्तिकहारः वर्षमेकं वर्षद्वयं वर्षचतुष्टयं तिष्ठति कालान्तरे छिन्नः भवति पुरातनः भवति तर्हि पुनः नूतनतया अपेक्षते खलु तर्हि मौक्तिकहारः वा भवतु चन्दनादिलेपनं वा भवतु अन्यान्य अलङ्कारादिकं वा भवतु तत्सर्वमपि क्षणिकमस्ति नश्वरमस्ति क्षीयन्ते खलु भूषणानि एतानि आभूषणानि क्षीयन्ते किं न क्षीयते कस्य क्षयः न भवति
किं न नश्यति नष्टं न भवति इति चेत् वाग्भूषणं भूषणं वाग्भूषणं अर्थात वाणी शुद्धा पवित्रा सुसंस्कारिता या वाणी वर्तते सा वाणी तत् संभाषणं तदेव खलु भूषणं सा एव खलु अलंकारः अतः सुसंस्कृता वाणी सुसंस्कृतं संभाषणं अत्यन्तं महत्वपूर्णमस्ति अस्माकं जीवने इदानीं संस्कृत संभाषणं एव किमर्थं महत्वपूर्णं अहम् आंग्ल संभाषणं करोमि अहम् मराठी संभाषणं करोमि किं मम जीवनं सुसंस्कृतं नास्ति वा अस्ति अवश्यम् अस्ति किन्तु एकम् अवगच्छन्तु मराठी वा हिंदी वा गुजराती वा एताः भाषाः कुतः उत्पन्नाः संस्कृतात् उत्पन्नाः संस्कृत भाषा सर्वासां जननी अस्ति तर्हि मूलं परित्यज्य किमर्थम् अन्यत्र आग्रहः अर्थात् अस्माकं मूलं किमस्ति संस्कृतम् संस्कृतं संस्कृतेर् मूलं तरूणां मूलवत् किल अर्थात् यथा वृक्षस्य मूलं भवति तथा संस्कृतेः भारतीय सभ्यतायाः भारतीय परम्परायाः मूलं यदस्ति तत् कुत्र अस्ति संस्कृत सर तुमचा आवाज येत नाही सर काफी नेटवर्क समस्या असते कापी समस्या सात पंच निमेषः तिष्ठन्तु कोऽपि एग्जिट् मा भवतु एतत्तु टेक्निकल् इश्यू अस्ति तत्र वयं किमपि कर्तुं न शक्नुमः तर्हि कापी समस्या स्यात् अतः महोदयः पुनः जोयिन् भवति एव अहं पृच्छामि अपि किम् अभवत् इति काल् कर्तुं सर कोणीही लेफ्ट होऊ नका एक मिनिट काही झालं असेल मी त्यांना फोन करते लगेच लाईट गेली त्यामुळे वायफाय कनेक्शन अच्छा नाही अहम तर ज्ञात होती अहम नाही क्षम्यता किं वदन्ति सुभाषितम् एकमस्ति खलु किं विघ्नैः पुनः पुनरपि प्रतिहन्यमानाः प्रारब्धमुत्तमजनाः न परित्यजन्ति श्रेयांसि बहुविघ्नानि अतः चिन्ता न कार्या कापि अहं वदन् आसं यत् किमर्थं संस्कृतम् एव अन्यासां भाषाणाम् अपेक्षया अधिकतया साग्रहम् अध्येतव्या इति चेत् इयं भाषा भारतीयभाषाणां जननी वर्तते तर्हि एकया अनया भाषया सर्वासां भाषाणाम् अधिगमः सरलतया जायते इदानीं पश्यन्तु एकम् औषधमस्ति कटु औषधमस्ति एकम् औषधमस्ति मधुरम् औषधमस्ति मधुरम् औषधं स्वीक्रियते चेदपि ज्वरः गच्छति कटु औषधं स्वीक्रियते चेदपि ज्वरः गच्छति तर्हि किं कुर्मः वयं किम् औषधं स्वीकुर्मः ज्वरगमनाय ज्वरस्य अपनयनाय मधुरम् औषधं स्वीकुर्मः किमर्थं यतोहि मधुरं सर्वेभ्यः मधुरं कस्मै न रोचते अन्यच्च रोगः अपि गच्छति तर्हि यदि सरलः उपायः अस्ति चेत्
सरलः उपायः अस्ति चेत् वयं कठिनम् उपायं न स्वीकुर्मः तथा अन्यभाषाः यथा सन्ति तदपेक्षया एका एव भाषा पठ्यते चेत् अस्माकं कृते सरलं भवति अतः आङ्ग्लम् इङ्ग्रजी वा भवतु मराठी वा भवतु हिन्दी वा भवतु तदपेक्षया संस्कृतभाषायाः अध्ययनेन सर्वमपि सुकरं जायते सरलं जायते भारतीयसंस्कृतिः संस्कृताश्रिता इति उच्यते तर्हि पश्यन्तु इतरभाषाः याः सन्ति हिन्दी आङ्ग्लं मराठी वा ताः केवलं सम्भाषणपर्यन्तमेव सीमिताः सन्ति आल् दीस् लेङ्ग्वेजेस् आर् लिमिटेड् टु ओन्लि कम्युनिकेशन् अर्थात् संवादपर्यन्तमेव तेषाम् उपयोगः किन्तु संस्कृतभाषा केवलं संवादपर्यन्तं सीमिता नास्ति इतोपि अग्रे एतस्यां भाषायां ज्ञानविज्ञानस्य भाण्डारः वर्तते तर्हि संस्कृतसम्भाषणं यदि ज्ञायते चेत् संस्कृतं पठितुं शक्नुमः संस्कृतं पठनं यदा ज्ञायते चेत् वयं पुस्तकानां ग्रन्थानाम् अध्ययनं कर्तुं शक्नुमः एतस्मिन् काले इदानीम् एतस्मिन् विश्वे इदानीं कोरोना महामारी अनन्तरं सर्वेपि योग अभ्यासं कर्तुम् उद्युक्ताः सन्ति आयुर्वेदमाध्यमेन योगमाध्यमेन प्रतिकारं कर्तुं सामर्थ्यं प्राप्नुवन्ति तर्हि योगः आयुर्वेदः एतत् कुतः आगतमस्ति एतत् संस्कृतेन आगतमस्ति योगश्चित्तवृत्तिनिरोधः एतत् योगसूत्रं संस्कृतभाषायां वर्तते आयुर्वेदस्य सर्वेपि संहिताग्रन्थाः संस्कृतभाषायां सन्ति तर्हि संस्कृतभाषाम् अधीत्य केवलं संवादः सम्भाषणम् एव नास्ति अपि तु देर् इस् अ लाट् आफ् स्कोप् बहुविध आयामाः सन्ति यत्र ज्ञानं विज्ञानं योगः आयुर्वेदः एतत् सर्वमपि प्राप्तुं शक्यते आङ्ग्लभाषां पठित्वा किं प्राप्तुं शक्यते केवलं कम्युनिकेशन् यू केन् कम्युनिकेट् ईज़िलि वित् अदर्स् तावदेव किन्तु ततोपि अधिकं किम् इतोपि अग्रे किम् इदानीं मोबैल् मध्ये अपि बहुविधभाषाः सन्ति इङ्ग्लिश् अपि अस्ति आप्शन् संस्कृतमपि अस्ति हिन्दी अपि अस्ति मराठी अपि अस्ति तर्हि किमर्थं संस्कृतस्य आग्रहः इत्युक्ते अन्यभाषाः केवलं मर्यादिताः सन्ति सम्भाषणपर्यन्तं संस्कृतभाषा सम्भाषणेन सह अलाङ्ग् वित् द कम्युनिकेशन् स्किल् इट् will present you the wisdom of ancient India. Asmakam Bharatasya ya parampara vartate gaurava shali itihasaha jajvalya itihasaha yatha swarali uktavati taha sarvatha asmabhi jnatum shakyate ataha samskruti jnanam vijnanam sambhashanena saha yadi praptavyam asti chet samskruta sambhashanasya agraha avasham karaniya एकः सामान्यः विषयः अस्ति पश्यन्तु प्राणी वर्तते कश्चन प्राणी श्वानः वा सिंहः वा यः कोऽपि वा सः खादति निद्राति पुत्रादिकम् उत्पादयति वयं मनुष्याः अपि किं कुर्मः भोजनं कुर्मः निद्रां कुर्मः पुत्रादिकम् उत्पादयामः तर्हि प्राणिनां मनुष्याणां च कः भेदः कोऽपि भेदः भवेत् खलु तेषामपि भाषा अस्ति प्राणिनामपि भाषा अस्ति वयं न अवगच्छामः ते सम्भाषणं कुर्वन्ति वयं न अवगच्छामः किन्तु तेषामपि भाषा अस्ति वयमपि भाषाणां कुर्मः अस्माकमपि मराठी गुजराती हिन्दी इतिवत् विभिन्नाः भाषाः सन्ति किन्तु प्राणिषु किं नास्ति यदस्मासु वर्तते आहार निद्रा भयमैथुनं च सामान्यम् एतत् पशुभिर्नराणां पशुः अर्थात् प्राणिः नरः अर्थात् मनुष्यः एतयोः सामान्यमस्ति अर्थात् समानं वर्तते किं किं समानं वर्तते आहारः निद्रा भयं मैथुनम् किन्तु ज्ञानं हि तेषाम् अधिको विशेषः ज्ञानेन हीनाः पशुभिः समानः किन्तु ज्ञानम् एकमस्ति त
तद् ज्ञानं मनुष्यं किं करोति पशुभ्यः दूरीकरोति अत एव वयं वदामः मनुष्यः पशुतः भिन्नः अस्ति शुनकः कुत्रापि गत्वा आहारं स्वीकरोति वयं तथा कुर्मः वा वयं गृहे उपविश्य सम्यक्तया स्वच्छं पवित्रं निर्मलं सर्वमपि अन्नं वयं स्वीकुर्मः कन्सेंट लेटर ची गरज नाही म्हणतात उषितं पर्युषितं गंधयुक्तं दुर्गंधयुक्तं अपि खादति तर्हि दोन वर्ष जर राहिले असतील तर कन्सेंट लेटर ज्ञानम् अस्माकं वर्तते मला कन्सेंट लेटर अस्माकं अस्ति सा बुद्धिः यदि इतोपि सुसंस्कृता भवति चेत् कियत् सम्यक् भवेत् कथं भवेत् सा सुसंस्कृता यथा मया आदौ उक्तं वाण्येका समलं करोति दोषं या संस्कृता धार्यते सुसंस्कृता वाणी यदि अस्ति चेत् अस्माकं शुद्ध विचारः उत्पद्यते वाणी शुद्धा भवतां व्यवहारोऽपि शुद्धः इतोपि एकं सुभाषितं वदामि संस्कृतभाषायाम् एतदेकं वैशिष्ट्यमस्ति सुभाषितानां बहु दिशानिर्देशकत्वं जीवने अस्ति तर्हि एकम् अन्यदेकं सुभाषितमस्ति यत्र उक्तमस्ति किं पञ्चभिः वकारैः पुरुषः लक्ष्यते पञ्चभिः वकारैः सम्यक् शृण्वन्तु पञ्चवकारः किं किं तद् वस्त्रेण वपुषा वाचा विद्यया विनयेन च वस्त्रेण वपुषा वाचा विद्यया विनयेन च एतैः पञ्चभिः वकारैः पुरुषः लक्ष्यते तस्य व्यक्तित्वं पर्सनालिटी ऑफ अ पर्टिक्युलर मैन कैन बी आइडेंटिफाइड बाय दीज फाइव वकारास् किं किम् अस्ति तद् वस्त्रं सः कीदृशं वस्त्रं धत्ते परिधानं करोति वेशभूषा तस्य वपुषा तस्य शरीरं कथमस्ति तथा अन्यत् किमुक्तमस्ति वाचा वाचा अर्थात् वाणी हू ही स्पीक्स कथं सः भाषते कथं सः सम्भाषणं करोति तेन अपि ज्ञातुं शक्यते सः मनुष्यः कथम् अस्ति तस्य व्यक्तित्वं कथं वर्तते कस्यापि वचनं श्रुत्वा वयं वदामः खलु सम्यक् भाषते मधुरभाषी मितभाषी सः किञ्चित् क्रूरः भाषते किमर्थं वयं वदामः तस्य वचनानि श्रुत्वा कश्चन कर्कशतया वदति कश्चन मधुरतया वदति कश्चन मृदुस्वभावतया वदति तर्हि यथा मनुष्यस्य स्वभावः तथा तस्य वाणी भवति तर्हि यदि वाणी सुसंस्कृता क्रियते संस्कारयुक्ता संस्कृतभाषायुक्ता यदि वाणी क्रियते चेत् तस्य व्यक्तित्वं पर्सनालिटी इतोपि वर्धते एव अतः वस्त्रेण वपुषा वाचा विद्यया विनयेन च विद्या तस्य अध्ययनं सः किं किं पठितवान् तदपि तस्य व्यक्तित्वं दर्शयति एवञ्च विनयः मोडेस्टि नम्रता इति यद्वयं मराठीभाषायां वदामः तद्द्वारा अपि सः पुरुषः कथमस्ति इति ज्ञायते अतः वाण्याः वाच बहुमहत्त्वं वर्तते तर्हि यदि वयं मराठीभाषया वदामः यदि वा वयम् आङ्ग्लभाषया वदामः चेत् तथा माहात्म्यं नास्ति यथा माहात्म्यं यदि वयं संस्कृतभाषया वदामः चेत् यतोहि संस्कृतभाषायाः सम्भाषणेन सम्भाषणकौशल्यमपि वर्धते तद्द्वारा वाणी सुसंस्कृता जायते वाणी सुसंस्कृता यदा भवति तदा विचारः शुद्धः जायते विचारः शुद्धः यदा भवति तदा चित्तं शुद्धं जायते ततश्च चरित्रमपि शुद्धं जायते तर्हि संस्कृतसम्भाषणस्य यः प्रवासः सम्भाषणेन आरभ्यते सः चरित्रपर्यन्तं गच्छति अतः सम्भाषणम् अत्यन्तं महत्त्वपूर्णमस्ति व्यवहारे उच्यते खलु शतेषु जायते वीरः सहस्त्रेषु च पण्डितः वक्ता दशसहस्त्रेषु दाता भवति वानवः अर्थात् वक्ता दशसहस्त्रेषु वक्तृत्वं सम्भाषणकौशल्यं तथा सरलं नास्ति दशसहस्त्रेषु कश्चन वक्ता भवति
किन्तु यथा मया उक्तम् अस्माकं कृते वक्तृत्व कौशल्यं नापेक्षते किन्तु संभाषण कौशल्यं तु प्राप्तुं शक्यते। लघु लघु वाक्यानि स्वीकृत्य वयं संस्कृतेन भाषणं कुर्मः। मम गृहम् अत्र अस्ति, तव गृहं कुत्र वर्तते, भोजनम् अभवत् वा इति लघु लघु वाक्यानि स्वीकृत्य अपि यदि वयं पठामः चेत् अस्माकं वाणी सुसंस्कृता जायते, तद्वारा च यथा मया उक्तं प्रवासः चरित्रपर्यन्तं गच्छति। यदि द्वादशवर्षेषु प्रतिवर्षम् इङ्ग्लिश् आङ्ग्लभाषां पठित्वापि यदि वयं संस्कृतं सम्भाषणम् आङ्ग्लभाषायां सम्भाषणं कर्तुं समर्थाः न स्मः चेत् एकवारं जस्ट् वि विल् ट्रै फार् 10 डेस् सम्भाषणशिबिरं, दशदिनात्मकस्य सम्भाषणशिबिरस्य एकवारं प्रयोगं कृत्वा पश्यन्तु। न 12 वर्षापर्यंत प्रत्येक वर्षी इंग्रजी भाषा शिकूनही जर का आपल्याला अस्खलित इंग्लिश बोलता येत नसेल तर मग एकदा हा प्रयोग करून पहा। 10 दिवसांचं संस्कृत शिबिर अटेंड करा तुम्ही, तिथे मन लावून ऐका, ऐकून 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 तुमचं श्रवण संस्कार चांगला प्राप्त होईल, त्या श्रवण संस्कारामुळे संभाषण कौशल्य प्राप्त होईल आणि त्यातून मी जसं म्हटलं तसं वाणीपासून सुरू झालेला हा प्रवास वाणीपासून चरित्रापर्यंत तुम्हाला घेऊन जाईल। या 10 दिवसांनंतर मात्र तुमचा अनुभव नक्कीच वेगळा असेल जो या 12 वर्षात तुम्हाला प्राप्त झाला नसेल। तुम्ही 12 वर्षात जो विश्वास प्राप्त केला नसेल इंग्रजी भाषा बोलण्याचा तो या 10 दिवसात नक्कीच तुम्हाला प्राप्त होईल संस्कृत बोलण्याचा। म्हणून तन्मयतेने एकाग्रतेने या भाषेशी गोडी लावा, आपोआप ती आत्मसात होईल आणि अनायासेन भवंतः सर्वे संस्कृतेन संभाषणं कर्तुं अवश्यं समर्थाः भविष्यन्ति इति मम विश्वासः अस्ति। अहमपि कदाचित् लघुछात्रः आसम्, आरम्भे ममापि केवलं भयम् आसीत् अरे कथं शक्यते वा संभाषणं कर्तुं, किन्तु काले काले क्रमशः अभ्यासेन तत्सर्वम् आगच्छति। अतः अभ्यासः भवेत्, संस्कारः भवेत्, वारं वारं तस्य प्रयासः करणीयः, तदा सर्वमपि सरलतया आगच्छति। अतः आत्मीयतया सम्यक् शृण्वन्तु, श्रवणसंस्कारेण भवतां शब्दकोशः वर्धते, शब्दकोशस्य संवर्धनेन अग्रे गत्वा वाक्यानि निर्मातु, वाक्यानि सरलपदानि उपयुज्य छोटी छोटी वाक्य बनवायला तुम्ही समर्थ व्हाल। पण त्यासाठी श्रवणसंस्काराच्या नंतर मग मात्र प्रयास हवा, प्रयत्न हवा तो बोलण्याचा। एक छोटस विनोदाचं एक सुभाषित आहे की अबद्धं वा सुबद्धं वा कुंतीपुत्रो विनायकः। याचं तात्पर्य काय, खरं आहे की खोट आहे की काही असो, कुंतीपुत्र विनायक हा, वस्तुतः कुंतीपुत्र आहे का पार्वतीपुत्र आहे विनायक, म्हणजे गणपती कोणाचा मुलगा आहे, पार्वतीचा आहे, परंतु कुंतीपुत्र विनायक असं खोटं जरी बोललं, मराठीत म्हणतात ना खोटं बोला पण रेटून बोला, तर इथे खोटं बोलायचं नाहीये तुम्हाला, परंतु थोडासा चुकीचं असेल तरीही हरकत नाही, परंतु बोला, बोलला तर पुढे तुम्हाला कळेल की काय चूक होतीये आणि काय चूक होत नाहीये, आणि बोलत जर तुम्ही बोललाच नाही तर तुम्हाला काय येत आहे हे पण कळणार। यः प्रयासं करिष्यति सः संभाषणं कर्तुं समर्थः भविष्यति, यः प्रयासमेव न करिष्यति सः कथं संभाषणं कर्तुं शक्नुयात्। अतः अबद्धं वा सुबद्धं वा कुन्तिपुत्र विनायकः, यत्किञ्चिदस्तु व्याकरणशुद्धं वा भवतु अशुद्धं वा भवतु आदौ आरंभकाले संभाषणं भवतु। लहान मूल जन्माला येतं त्यावेळेला त्याला घरात सगळे असंच अपेक्षित ठेवतात का की नाही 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 तुम्ही छान शुद्ध आणि स्पष्ट बोलायला हवं। उलट मोठी लोक सुद्धा आजोबा आजी पासून मावशी असो आई असो बाबा असो सगळे त्या मुलाशी लहान बनून बोलतात। तो बोबडं बोलत असेल तर हे पण बोबडं बोलतात, तो चुकीचं बोलत असेल तर हे पण चुकीचं बोलतात, परंतु त्याला बोलू देतात, बोलवतात, त्याच्या मुखातून त्या शब्दांचा प्रयोग येऊ देतात का, कारण चुकीचं का असे ना बोलून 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 एक दिवस तो योग्य ते बरोबर ते बोल। आता
यथा गृहे म्हणून सुरुवातीला मी म्हटलं की जसं कुटुंबातील एखादं छोटं मूल भाषा शिकतं तसं ही भाषा शिकण्यासाठी तुम्हाला मूल बनायचंय आणि मूल बनून मुलाची कशी चूक माफ असते तशी तुमची सगळी चूक माफ असणार आहे. तुम्ही चुका करा परंतु बोला आणि बोलत बोलत राहाल तर काही दिवसांनी नक्कीच तुम्हाला मग सुंदर संभाषण करण्यात तुम्हाला शक्य होईल, तुम्ही समर्थ व्हाल. आता हा पुनरेकवारम अहम वदामी. अभ्यासेन तु कौन्तेय इति यथा वदति श्रीकृष्णः अर्जुनम तथा भवद्भ्योपि वदामी. अभ्यासेन, अभ्यास याचा अर्थ वाचायचा अभ्यास नाही, प्रॅक्टिस, सराव ज्याला आपण मराठी म्हणतो. वारंवारं प्रयासं कुर्वन्तु दशदिनानि शिबिरं कृत्वा पुनः स्वमित्रेषु स्वगृहे प्रयासं कुर्वन्तु, संभाषणं कुर्वन्तु. यतो हि अस्माकं भारतीयपरम्परा अस्ति, किम् आचार्यात् पादमाधत्ते पादं शिष्यः स्वमेधया पादं सब्रह्मचारिभ्यः पादं कालक्रमेण. तु म्हणजे आपल्या भारतीय परंपरेत गुरुकुल पद्धतीने जे शिक्षण दिल्या जायचं त्या शिक्षण पद्धतीत असं म्हटलं जायचं की केवळ 25% भाग, एक पाद म्हणजे एक भाग आचार्य शिकवतात विद्यार्थ्याला. मग बाकी 75% कसं मिळतं त्याला? तर पादम शिष्यः स्वमेधया, एक चतुर्थांश भाग तो आपल्या बुद्धीने प्राप्त करतो, स्वतःच्या सेल्फ डेव्हलपमेंटने प्राप्त करावा लागतो. एक चतुर्थांश भाग कसा मिळतो त्याला? पादम सब्रह्मचारीभ्यः, तुमच्या मित्रांसोबत गप्पा मारून, तुमच्या वर्तुळात असणाऱ्या तुमच्या सहाय्याध्याय येतोय आवाज? तरी पादम सब्रह्मचारीभ्यः भवतां सहाध्यायिनः ये सन्ति, तुमचे जे सहपाठी असतील त्यांच्यासोबत बोला, संभाषण करा, चुकीचं असेल कसंही असेल ग्रुप्स बनवा, एका ग्रुपमध्ये ठरवा की यात आपण आज संस्कृतातच बोलायचं, उद्या यात संस्कृतात बोलणार, इति एवं प्रकारेण पादम सब्रह्मचारीभ्य. आणि उर्वरित जे शुद्ध अस्खलित संस्कृत आहे ते कालक्रमाने, पहिल्याच दिवशी काही सगळे पारंगत होत नसतात, कालांतराने ते होत असतं. म्हणून शिक्षण पद्धतीचा हा क्रम नेहमीचा ठरलेला आहे की एकाच दिवशी सगळं काही तुम्हाला येणार असं शक्यच नाहीये, काही गोष्टी काळानुसार येत राहतात, सुरुवात करावी लागते. तर ती सुरुवात तुम्ही या संस्कृत संभाषण शिबिराच्या माध्यमातून कराल आणि आत्मीयतेने संस्कृत अध्यात करून सर्वेपि दशदिनानंतरम दशदश वाक्यानी न्यूनातिन्यूनं प्रतिदिनं संस्कृतेन वक्ष्यन्ति वक्तुं समर्थाः भवन्ति इति मम विश्वासः. अतः अद्य पुनरेकवारं सर्वेभ्यः अहं शुभाभिनन्दनानि, शुभेच्छाः प्रदाय विरमामि. एतस्य महाविद्यालयस्य प्राचार्या वसुधा पुरोहित महोदया एवञ्च अस्माकं सहयोगिनी डाक्टर् मीनल् श्रीगिरिवार विभागप्रमुखा संस्कृतस्य, सर्वदा सोत्साहम् एतादृश उपक्रमान् आयोज्य संस्कृतस्य प्रेरणां दातुं छात्राय सर्वदा प्रयासं करोति, अतः तस्याः अपि अभिनन्दनानि. एवञ्च शिबिरमिदं सर्वथा सफलं भूयात् इति निवेद्य विरमामि विस्तरात्. धन्यवादः. धन्यवाद महोदयः, अतीव सरलतया भवान् उक्तवान्, अतीव सरलतया यानि उदाहरणानि दत्तानि तानि एतावदेव आसीत् यत् छात्राः या एतावत्पर्यन्तं कदापि संस्कृतं न पठितवत्याः ताः अपि अवगन्तुं शक्नुवत्याः. धन्यवाद महोदयः. अहं जानामि भवान् बहु व्यस्तः अस्ति, तथापि भवान् अस्माकं कृते एतत् समयं दत्तवान्, अतः धन्यवादः. इदानीं स्वराली प्राचार्य महोदयां विनन्तिं करोतु. धन्यवाद महोदय, भवतः मार्गदर्शनेन धन्याः वयम्. अधुना अहम् अस्माकं महाविद्यालयस्य प्राचार्या, अस्माकं मार्गदर्शिका डाक्टर् वसुधा पुरोहित महोदया अध्यक्षीय समारोपं कर्तुं प्रार्थयामि. नमस्कार, ऐकू येत आहे? हो मॅडम. हा हो हो ऐकू येत आहे. मी मला वाटतं ऑड मॅन आउट होईन का, कारण इतक्या सुंदर संस्कृत प्रचुर भाषेमध्ये हे सगळं तुमचं एकूण कार्यक्रम चालला आहे आणि त्यामध्ये मी मराठी भाषेमध्ये इथे माझं मनोगत व्यक्त करते आहे, पण आता त्याला पर्याय नाही, कारण संस्कृत भाषा बोलणं ही माझ्या अजिबातच आवाक्यातली गोष्ट नसल्यामुळे
मी जे काय आता बोलणार आहे ते थोडस मराठीतच बोलणार आहे. सुरुवातीला स्वरालीने कार्यक्रमाची जी अतिशय सुमधुर सुरुवात केली, स्वराली तुझ खूप खूप कौतुक. आणि कार्यक्रमाची सुरुवात इतकी सुंदर झाल्यामुळे हा पुढचा कार्यक्रम उत्तरोत्तर उंची गाठत जाणार ह्याबद्दल मनामध्ये एक विश्वास निर्माण करून दिला असतो. त्याबरोबरच मला आमच्या महाविद्यालयाच्या संस्कृत विभागाचं या ठिकाणी विशेष अभिनंदन करायचं आहे. आजचे आपले जे प्रमुख वक्ते आहेत डॉक्टर पराग जोशी सर, सरांना मला आवर्जून सांगायचं आहे की हा जो संस्कृत संभाषणाचा 10 दिवसांचा वर्ग आहे, हा वर्ग किंवा हे शिबिर म्हणूया, गेल्या 4 वर्षांपासून सातत्याने महाविद्यालयामध्ये संस्कृत विभागाच्या वतीने आयोजित केला जातो. संस्कृत विभागाने संस्कृत भाषेच्या आपण असं म्हणू की प्रचारासाठी म्हणा किंवा संस्कृत भाषेचं महत्व विद्यार्थ्यांपर्यंत पोहोचवण्यासाठी आमच्या महाविद्यालयातील संस्कृत विभाग नेहमी अग्रेसर असतो. वेगवेगळ्या प्रकारच्या प्रश्नमंजुषा स्पर्धा घेणं, स्तोत्र पठण स्पर्धा, लॉकडाऊन मध्ये सुद्धा ह्या उपक्रमांचं सातत्य राखणं, या सर्व बाबतीत संस्कृत विभागाने त्यांची परंपरा कायम ठेवलेली आहे. आणि म्हणून संस्कृत विभाग प्रमुख डॉक्टर मीनल श्रीगिरीवार आणि त्यांचे सहकारी यांचं मी सुरुवातीला अतिशय मनापासून अभिनंदन करते. आणि त्याच उपक्रमाचा हा एक भाग असल्यामुळे आजचं जे लेक्चर आहे सर मी बऱ्यापैकी ते ऐकत होते आणि बऱ्याचशा गोष्टी मला समजल्या. त्यातलं एक जे मला विशेष महत्वाचं वाटलं की संस्कृत संभाषणामुळे वाणी शुद्ध होते, वाणी शुद्ध झाल्यामुळे विचार शुद्ध होतात, विचारांमुळे चित्त वृत्ती माणसाची शुद्ध होते आणि शेवटी व्यक्ती चारित्र्य संपन्न बनते. हा जो विचार सरांनी त्यांच्या व्याख्यानातून विद्यार्थ्यांपर्यंत पोहोचवला तो मला अतिशय महत्वाचा वाटतो. मला स्वतःलाही भाषा विषयाची आवड आहे, भाषा विषयाच्या विचार कौशल्य नेहमी जातात, श्रवण वाचन लेखन आणि संभाषण. तर हे संभाषण कौशल्य विकसित होण्यासाठी या संस्कृत संभाषण शिबिराचा विद्यार्थ्यांना नेहमीच फायदा होतो. 10 दिवस हे शिबिर विद्यार्थी जेव्हा बाकीच्यांनी त्यांची माईक म्यूट करा, आवाज येतोय मध्ये. तेव्हा विद्यार्थ्याच्या व्यक्तिमत्वामध्ये परिवर्तन घडून येतं हे नक्कीच. आणि म्हणून संस्कृतचा अभ्यास करणारे विद्यार्थी किंवा संस्कृतचे सर्व अभ्यासक ह्यांच्या व्यक्तिमत्वामध्ये इतर व्यक्तिमत्वांपेक्षा मला नेहमीच फरक जाणवतो. आणि आता पराग जोशी ह्यांचे विचार ऐकताना, त्यांची वाणी ऐकताना मला पदोपदी तो अनुभव येत होता. आणि त्यासाठी मला सर तुमचे पण खूप कौतुक करायचं आहे, तुमचं अभिनंदन की वक्ता दश सहस्त्रुषु हे पण तुम्ही जे सांगितलं ते पण अतिशय महत्वाचं आहे. तुम्ही उत्तम वक्ता असणं, पण उत्तम वक्ता होण्यासाठी आधी श्रवण कला अवगत असणं, वाचन कला अवगत असणं आणि त्यानंतर शेवटी मग तुम्ही संभाषण
कारण संभाषण म्हणजे तुम्ही जे वाणीद्वारे स्वतःला व्यक्त करता, ती वाणी जितकी शुद्ध पवित्र असेल तेवढी ती व्यक्ती ही खरोखर एक म्हणजे गुड ह्युमन बीइंग आपण ज्याला म्हणू, एक चांगला माणूस त्यामधून निर्माण होऊ शकतो यामध्ये काही शंका नाही. मला वाटतं एवढं मनोगत मला ह्या निमित्ताने व्यक्त करावं असं वाटलं. आणि हा एक नवीन विचार मला स्वतःलाही तो खूप भावला की वाणीच्या शुद्धतेमुळे व्यक्तिचारित्र्य संपन्न होण्यासाठी हे वाणीची शुद्धता पवित्रता ही फार महत्वाची असते. आजच्या ह्या व्याख्यानाचा हा संदेश आहे असं मी समजते आणि या ठिकाणी थांबते. धन्यवाद. थँक्यू मॅडम. धन्यवाद मॅडम. धन्यवाद महोदया. कार्यक्रमस्य अंतिम चरणे आभार प्रकटनं करोतु इति अहं प्राध्यापिका प्रतिभा धोंडकर महोदयां प्रार्थयामि. नमो नमः. अहं प्राध्यापिका प्रतिभा धोंडकर आभार प्रकटयामि. प्रतिवर्षे एव संस्कृत विभाग द्वारा संस्कृत संभाषण शिबिरस्य आयोजनम् अस्मिन् वर्षे अपि कृतम्. अस्मिन् कार्यक्रमे प्रमुख वक्ता रूपेण डॉक्टर पराग जोशी महोदयः लब्धः. महोदयस्य बहूनि व्याख्यानानि अन्तर्जाले वयं श्रुतवन्तः. तदा आरभ्य महोदयस्य सरल ज्ञानपूर्ण संस्कृतभाषणम् अस्माकं छात्राः अपि शृण्वन्तु इति अस्माकं मनीषा आसीत्. सा मनीषा इदानीं फलरूपा जाता. अतः महोदयस्य सरला कर्णमधुरा गीर्वाणवाणी श्रुत्वा धन्याः वयम्. अतः पुनः एकवारं महाविद्यालयतः महोदयान् प्रति आभारं प्रकटयामि. अस्माकं प्राचार्या डॉक्टर वसुधा पुरोहित महोदया सदा अस्मान् मार्गदर्शनं कृत्वा प्रेरयन्ति. अतः महोदयान् प्रति अहम् आभारं प्रकटयामि. संस्कृत विभाग प्रमुखा डॉक्टर विनल श्रीगिरिवार महोदया कार्यक्रमस्य आयोजनं कृतवती. अतः महोदयान् प्रति अहम् आभारं प्रकटयामि. कनिष्ठ महाविद्यालयस्य प्राध्यापिका माधुरी भावसार महोदयान् प्रति अपि अहम् आभारं प्रकटयामि. उपस्थिताः सर्वान् प्रति अहम् आभारं प्रकटयामि. शान्तिमन्त्रेण कार्यक्रमस्य समारोपः भवति. धन्यवाद. शान्तिमन्त्रम् शान्तिमन्त्रम् अविनाश सर. नमो नमः. अहम् अविनाश खाडे. अहम् एकात्मता शान्तिमन्त्रं गायनं करोमि. इयं वैदिका मन्त्रदृशः पुराणा इन्द्रं यमं मातरीश्वानमाहुः वेदान्तिनो निर्वचनीयमेकम् यं ब्रह्मशब्देन विनिरीर्दिशन्ति शैवायमीशं शिवैत्यवोचन् यं वैष्णवा विष्णुरीते स्तुवन्ति बुद्धस्तथा हर्निते बौद्धजैनाः तच्छ्रीयकालेति च सीखसन्तः शास्तेति केचित् प्रकृतिः कुमारः स्वामीति मातेति पीतेति भक्त्या यं प्रार्थयन्ते जगदीशितारं स एक एव प्रभुरद्वितीयः स एक एव प्रभुरद्वितीयः स एक एव प्रभुरद्वितीयः. ॐ सहनावतु सहनो भुनक्तु सह वीर्यं करवावहै तेजस्विनावधितमस्तु मा विद्विषावहै. ॐ शान्तिश्शान्तिश्शान्तिः. शुभं भवतु. धन्यवादः महोदय. भवान् सूचनामपि वदतु, एतदनन्तरं भवान् तत् प्रेषयति लिङ्क्.
अत्र एतदनन्तरम् अहं गूगल् मीट् लिंक् प्रेषयामि. तदनन्तरम् अद्यतन केवलं परिचयः महोदयः पाठयति, तर्हि एतदनन्तरम् अपरम् एक लिंक् अस्माकं ग्रूप् उपरि आगच्छति. तर्हि इतः एक्सिट् भूत्वा तत्र जॉइन् करोतु. एक पञ्चनिमेषः भवति, पञ्चनिमेषानन्तरं तत् प्राप्नोति. पुनः एकवारं सर्वेषाम् अहम् आभारं प्रकटयामि, विशेषतः अस्माकम् अद्य डाक्टर् पराग् जोशी महोदयः अस्मान् यत् मार्गदर्शनं कृतवन्तः. सत्यं सर्, बहु सरलतया भवान् उक्तवन्तः. अहम् एवं वदामि, इदानीं रेकार्डिङ्ग् एतत् करोतु, आफ् करोतु.